हरिः ओम् आगमार्थं देवानाङ्गमनार्थं रक्षतां कुरु घण्टार्वन्नित्यं देवताक्वारलाञ्छनम् एष रक्षोहर श्रीमान्तर्वादविराजनः अनेन घण्टार्गर्तवादयेतामनोहरं देहो देवालय प्रोक्तो जीवो देवस्नाशनः यजैर्ज्ञानजन्मार्गं सोऽहं भावेन पुररेत अथ द्वारपालकपूजां करिष्ये ओं पुरद्वारे द्वारश्रीमाधात्रेर्मविधात्रे नमः दक्षिणद्वारे द्वारश्रीमातुण्डान्मः प्रदण्डान्मः पश्चिमद्वारे द्वारश्रीमा जजान्मः जजान्मः उत्तरद्वारे द्वारश्रीमः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि ओं ह्रीं परमात्माद्यशेर गुरुपारम्पर्यक्रमेण स्वगुरुपादाम्बुजं यावत्ता प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कुम्भोदेवता आधारविक्यमनादनाय नमः पृथ्वीत्वयाधृता लोका देवित्वमुष्टुनाधृता पंचधारयमान् देवी पवित्रं गुरुरासनं कूर्मासनाय नमः अपसर्पन्ते भूता ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारस्ते नशन्तुवादिनः तीक्ष्णतमश्रमः अकाजाकपान्दधनोपमा भैरवाय नमस्तुभ्यं ज्ञानधातुमर्हसि अपक्रामन्दभूतात्या सर्वेते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे ॐ क्षं लं लं यं अस्त्राय फट् ॐ गुङ्गुरुभ्यो नमः गङ्गणप्रदे नमः गङ्गुर्गाजी नमः क्षं क्षेत्रमानाय नमः संसरस्वती नमः पं परमात्मने महाब्रह्मस्य ब्रह्मर्षि हिरिवी गायत्री छन्दः ब्रह्म परमात्मा देवता प्राणायामि विनियोगः ओं भूः भुवः ओं सुवः महं जपन्तवः ओं सत्यम् ओमाभो ज्योतिर्भवनं ब्रह्मभूतस्वरम् ओं नमो नारायणाय गङ्गाद्यासर्वतीर्थाः सन्निहिताः सन्तु श्रीगङ्गे श्रीभागीरथे तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतजेनैमे स्वस्तिरस्वः स्वस्तिर्मानुभेभ्यः ऊर्ध्वन्निगातुभयशतं छन्दोस्तुतिपदे शञ्चतुष्पदे ॐ शान्तिः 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 आत्मशरीरशुद्धिरस्तु कलशार्चनं करिष्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाजाः मूले रुद्रस्थितो ब्रह्मा मध्ये मातगणास्पदाः कुक्षौ तथागराश्रवे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथ यजुर्वेदसामवेदो ह्यधर्मणः अङ्गैश्चैराश्रवे कलहंसमाहिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आयान्तु उपमदेहस्य सर्वदक्षकारकाः सर्वे समुद्राश्रितसरितस्तीर्थानि जलाधाराः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु कलशदेवताभ्यो नमः ध्यानावाहनानि षोडशोपचारपूजां समर्पयामि आत्मने नमः अन्तरात्मने नमः गन्धपुष्पाक्षतधूपदीपनैवेद्यनमस्कारादि सर्वोपचारपूजां समर्पयामि ॐ स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षानिधमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जनमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव ठममृती भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चन्यायद्भय पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् पाञ्चन्यायद्भय पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् पाञ्चन्यायद्भय पद्मगर्भाय धीमहि तन्नः शङ्खप्रचोदयात् त्रैलोक्यां यानि तीर्थानि वासुदेवस्याद्य शङ्खे तिष्ठन्राजेन्द्र तस्मात् शङ्खं प्रभूजेत् तम्बुरासागरोत्पन्नोष्णा विधृतक्रे गर्भादेवानि नारीणं विषीयन्ते सहस्रदा तव नादेन पातानि पाञ्चतन्दिनमोऽस्ते इलय्यान्ति पापानि भवद्भास्करोदये दर्शनानि शङ्खस्य किं पुरस्परसने ऋतु नत्वा शङ्खङ्ग्रे कृत्वा मन्त्रे रेवुष्टमी स्नापित गोविन्दं तस्य पुण्यवन्दकं शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्तिस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य दन्तोजं भावितं केशवोपरि अङ्गलग्नमनुष्याणां ब्रह्महत्यायुनन्दहेत् भो दीपदेविरोस्तुं कर्मसाख्यैः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुत्रो भव दीपाधारयन्त्रा नमः महालक्ष्मी नमः षोडशोपचारपूजां समर्पयामि अद्य पूर्वोच्चरितेमूलविषयेणाजां शुभतिथौ करिष्यमाणकर्मणः निर्विघ्नेन प्रतिमाप्त्यर्थं श्रीमहागणपतिप्रधानसिद्ध्यर्थं महागणपतिपूजां करिष्ये ॐ गणानां त्वा गणपतिं भावहे कविं कवीनामुपमश्रवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्नन्दोदिविश्रीधातम् ॐ भूः गणपतिमावाह्यामि ॐ भुवः गणपतिमावाह्यामि ॐ स्वः गणपतिमावाह्यामि ॐ भूर्भुवस्वः श्रीमन्महागणपतिमावाह्यामि आवाहितमहागणपते नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादाग्नयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमानवरीं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षरान् समर्पयामि नामपूजां करिष्ये ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकण्डकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपते नमः द्वारकापूजां समर्पयामि धूपमाघ्रापयामि ध्यानम् आवाहनं पाद्यं मर्घ्यं मातमनिं स्नानं वस्त्रं धूपमाघ्रापयामि
वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेयस्रवदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि धूरतिधूरुधूरुं तन्दुन्धोरुभजं बिन्धोर्भावः धूपमाघ्रापयामि हाद्यन्द्रवत्तनियुक्तमन्दिराजोडितं दीपं ग्रहाणदेवीशा तैलोक्यतमिरापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्रऋषिः गायत्री छन्दस्मिनादेवता तत्सवितुर्वरेण्यं मृगोरेवस्मैमहे योजोर्ध्वर्यात् ठम् अमृती भवा सत्यं वर्तेन वर्षिञ्चामि महागणपतिदेवानिवेद्यार्थैनं कदलीफलं महानिवेद्यनिवेदयामि तत्सदमृतमस्तु अमृतोस्मृति स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा कृपया परिरक्षिणाध्ये अमृतपानीयं समर्पयामि समर्पित कदलीफलं महानिवेद्यं विसर्जयामि तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे कर्पूरमङ्गलनीराजने योगः नीराजनार्थे पुष्पाक्षतां समर्पयामि सकलाराधनैस्वर्चितमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् क्षेत्रस्य प्रतिनाव्यगं हितेन विनावसि कामश्वम्बोषजित्मासरोपणादीर्षे क्षेत्रमालाय नमः वास्तवप्रजानीकस्मान् स्वामीनो नमेवो भवानः यत्त्वेमहे प्रतिन्नोजस्व छन्नहेरद्वदेशन्स्प्रे मेवहावास्तोष्णे विश्वारूपाण्याभिषन् सखा सुषैव एधिनः गणपतिक्षेत्रमालास्तोष्टविद्यान् नमः प्रार्थयामि नमस्करोमि ॐ सुमुखश्रीकरन्तश्चाकविलोकशकर्णकः लम्बोदर्ष्टविकलो विघ्नराजोगणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रविलाननः द्वादशीतानि यः पठेर्मयार्पि विद्यारम्भैर्विवाहैर्प्रवेशैर्कमै तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य विराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ॐ स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्यजा प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराः कल्पे वैवस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहरवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिसंवत्सराणां मध्ये क्रोधिनामवत्सरस्य उत्तरायणे हेमन्तर्तौ वसन्तर्तौ वैशाखमासे कृष्णपक्षे अद्य अमावास्यायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ ममोपात्तदुरितक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासरजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषण इदानीन्तनमनुष्येतु जन्मविशेषं प्राप्तवतोः आर्द्रानक्षत्रे मिथुनराशिराजस्य मञ्जुला मय्यन्नामधेयस्य मृगशिरा नक्षत्रे किरण्नामधेयस्य श्रीधरनामधेयस्य श्रवणानक्षत्रे मकरराशिराजस्य शशिशेखरनामधेयस्य स्वातिनक्षत्रे तुलाराशिराजस्य प्रकाशवसय हिरेमठनामधेयस्य पूर्वानक्षत्रे सिंहराशिराजस्य प्रार्थना आचार्यनामधेयस्य आर्द्रानक्षत्रे मिथुनराशिराजस्य बसवदेवनामधेयस्य वेणुनामधेयस्य शुभनक्षत्रे शुभराशिराजस्य केशवनामधेयस्य कुलकर्णीनामधेयस्य पुनसोनक्षत्रे मिथुनराशिराजस्य विजयनामधेयस्य पूर्वाषाढानक्षत्रे धनुराशिराजस्य विकासनामधेयस्य आश्लेषानक्षत्रे कर्काटकनाशिराजस्य वेङ्कटेशशर्मणः पुनसोनक्षत्रे कर्काटकनाशिराजस्य रामकुण्डमहादेवभण्डिनामधेयस्य रामकुण्डमहादेवभण्डिनामधेयस्य तुलाराशिराजस्य सुब्रह्मण्यवीनामधेयस्य चतुर्नानक्षत्रे कुम्भराशिराजस्य जयम्मानाम्याः मकरराशिराजस्य उत्तराषाढानक्षत्रे मन्वितगौडनामधेयस्य सिंहराशिराजस्य दयानन्दनामधेयस्य कुम्भराशिराजस्य रमेशनामधेयस्य तुलाराशिराजस्य सचिन्नामधेयस्य पुष्यानक्षत्रे कर्काटकराशिराजस्य लक्ष्मी संजीव नालसंगिनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशिराजस्य संजीव हलसंगिनामधेयस्य कृत्तिकानक्षत्रे वृषभराशिराजस्य रेणुकुमारनामधेयस्य कृत्तिकानक्षत्रे वृषभराशिराजस्य अय्यन्
तिप्पट्टिनामधेयस्य विशाखानक्षत्रे तुलाराशिजातस्य राजु यस्नामधेयस्य तुलाराशिजातस्य संगप्पनामधेयस्य अश्विनीनक्षत्रे मेषराशिजातस्य डी ईरण्णनामधेयस्य स्थानकृते कन्याराशिजातस्य प्रकाशनामधेयस्य आर्द्रानकृते मिथुनराशिजातस्य हिरेमठ डीएस हिरेमठनामधेयस्य मूलानक्षत्रे धनुराशिजातस्य विजयकुमारनामधेयस्य वृषभराशिजातस्य बसवराजनामधेयस्य मूलानक्षत्रे धनुराशिजातस्य चिन्नप्पनामधेयस्य शतविशानक्षत्रे कुम्भराशिजातस्य के सुब्रह्मण्य भट्टनामधेयस्य आर्द्रानक्षत्रे मिथुनराशिजातस्य प्रतिमानां याः उत्तराभाद्रानक्षत्रे मीनराशिजातस्य एम आर सत्यनारायणगुप्तनामधेयस्य रेवतीनक्षत्रे मीनराशिजातस्य उज्जम्मनहल्लि शिवकुमारनामधेयस्य मीनराशिजातस्य केशवगौडनामधेयस्य अश्विनीनक्षत्रे मेषराशिजातस्य दत्तात्रेयनामधेयस्य शुभनक्षत्रे शुभराशिजातस्य लिखित आर नामधेयस्य भरणीनक्षत्रे मेषराशिजातस्य शारदानां याः श्रवणानक्षत्रे मकरराशिजातस्य पूर्णिमानां याः धनिष्ठानक्षत्रे कुम्भराशिजातस्य कार्तिक चौधरी नामधेयस्य आर्द्रानक्षत्रे मिथुनराशिजातस्य केवी अरुण नामधेयस्य चित्तानक्षत्रे कन्याराशिजातस्य ज्योतीनां याः उत्तराषाढानक्षत्रे मकरराशिजातस्य मोनिषानां याः कुम्भानक्षत्रे सिंहराशिजातस्य धनिष् नामधेयस्य पूर्वाभाद्रानक्षत्रे धनुराशिजातस्य शेषरेखरनामधेयस्य सिंहराशिजातस्य पद्मानक्षत्रे शरिताशेखरनामधेयस्य उपानक्षत्रे सिंहराशिजातस्य आश्लेषानक्षत्रे आस्तासुहासनामधेयस्य उत्तराभाद्रानक्षत्रे धनुराशिजातस्य अभासः शेखरनामधेयस्य अनुसोनक्षत्रे मिथुनराशिजातस्य अरुण नामधेयस्य रेवतीनक्षत्रे मीनराशिजातस्य अमितानां याः पूर्वाषाढानक्षत्रे धनुराशिजातस्य सूरज सरोजानां याः मूलानक्षत्रे धनुराशिजातस्य नरसिंहमूर्तिनामधेयस्य स्थानक्षत्रे कन्याराशिजातस्य मणिकण्ठनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिजातस्य सुजातानां याः शतविशानक्षत्रे कुम्भराशिजातस्य शुभनक्षत्रे शुभराशिजातस्य मूलानक्षत्रे धनुराशिजातस्य नामधेयस्य जयप्रकाशनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशिजातस्य हरीशनामधेयस्य मिथुनराशिजातस्य गणेशनामधेयस्य धनिष्ठानक्षत्रे मकरराशिजातस्य बालाजी एम नामधेयस्य शतविशानक्षत्रे कुम्भराशिजातस्य भास्करनामधेयस्य धनुराशिजातस्य मल्लिकार्जुननामधेयस्य वृश्चिकराशिजातस्य शिवमूर्तय्य कुन्दगोळनामधेयस्य शुभनक्षत्रे शुभराशिजातस्य गिरीशनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशिजातस्य कृष्णप्पनामधेयस्य शुभनक्षत्रे शुभराशिजातस्य कोटिप्पभरमनामधेयस्य मिथुनराशिजातस्य राजेशनामधेयस्य स्वातिनक्षत्रे तुलाराशिजातस्य वसुन्धरानां याः रोहिणीनक्षत्रे वृषभराशिजातस्य मूर्तिनामधेयस्य शुभनक्षत्रे शुभराशिजातस्य कृपानां याः वृषणानक्षत्रे मिथुनराशिजातायाः अन्नपूर्णानां याः मेषराशिजातस्य शशिषि शिवलीलानां याः कुम्भराशिजातायाः वीरेश मालगारनामधेयस्य वृषभराशिजातस्य अनुषानां याः वृषभराशिजातस्य कृत्तिकानक्षत्रे गणेशप्रसादनामधेयस्य शतविशानक्षत्रे कुम्भराशिजातस्य लतानां याः अश्विनीनक्षत्रे मेषराशिजातस्य सुमित्रा मृत्युञ्जय कुलपतिनामधेयस्य कुम्भराशिजातस्य वासुदेवनामधेयस्य वृषभरोहिणीनक्षत्रे वृषभराशिजातस्य श्रीगौरी नाम्न्याः अनुराधानक्षत्रे वृश्चिकराशिजातस्य रोहित ऋतु नाम्न्याः चित्तानक्षत्रे तुलाराशिजातस्य भूविकानां याः उत्तराषाढानक्षत्रे मकरराशिजातस्य शारदा शुभोदरनामधेयस्य कुम्भराशिजातस्य सुभद्रानाम्न्याः कुम्भराशौ शतविशानक्षत्रे जातस्य तिम्मरायप्पनामधेयस्य स्वातिनक्षत्रे तुलाराशिजातस्य
मञ्जुनाथप्पनामधेयस्य सिंहराशोजातस्य मघानक्षत्रे जातस्य लक्ष्मीनारायणनामधेयस्य मेषराशोजातस्य अश्विनीनक्षत्रे महादेवनामधेयस्य सिंहराशोजातस्य अनिलनामधेयस्य मेषराशोजातस्य अश्विनीनक्षत्रे जातस्य राजूनामधेयस्य रेवतीनक्षत्रे मीनराशोजातस्य शान्तलानाम्न्याः कुम्भराशोजातस्य पूर्वाभाद्रानक्षत्रे जातस्य विद्यानाम्न्याः पूर्वाषाढनक्षत्रे धनुराशोजातस्य रविकुमारनामधेयस्य कुम्भराशोजातस्य पूर्वाभाद्रानक्षत्रे जातस्य अक्षितानाम्न्याः सिंहराशोजातस्य मघानक्षत्रे योगेशनामधेयस्य धनुराशोजातस्य मूलानक्षत्रे प्रसादनामधेयस्य वृश्चिकराशोजातस्य विशाखानक्षत्रे वृश्चिकराशोजातस्य ममतानाम्न्याः मघानक्षत्रे सिंहराशोजातस्य मल्लेशप्पनामधेयस्य मलेमहादेश्वरनामधेयस्य शतविधानक्षत्रे कुम्भराशोजातस्य विश्वनाथकुलालनामधेयस्य शतविधानक्षत्रे कुम्भराशोजातस्य योगेशबाबुनामधेयस्य धनुराशोजातस्य मूलानक्षत्रे हर्षानामधेयस्य कर्काटकनाशोजातस्य पुष्यानक्षत्रे पुष्पलतानाम्न्याः कन्याराशोजातस्य हस्तानक्षत्रे जातस्य शिवकुमारनामधेयस्य मकरराशोजातस्य धनिष्ठानक्षत्रे आर्यं जोशीनाम्न्याः नामधेयस्य रोहिणीनक्षत्रे जातस्य सौम्या रमानन्दनामधेयस्य आरद्रानक्षत्रे मिथुनराशोजातस्य यस्यं रूपादेवीनाम्न्याः मिथुनराशोजातस्य पुरुषोनक्षत्रे जातस्य सुमङ्गलानामधेयस्य सुमङ्गलाकलशापुरनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य सरोजा वीरप्प कलशापुरनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य अशोकनामधेयस्य उत्तराषाढनक्षत्रे मकरराशोजातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं श्रीदेवालये आगतानां समस्त आस्तिकभक्तमहाजनानां च सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतद्भगवन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रहवृक्षच्छेद धान्यरोप्य पुरस्तेज शूद्रप्रेष्यत्व अन्त्यहीनसख्य सुतत्यागदानविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आदताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परधारापहरण मांसादि निषिद्धभक्षण निमित्तानां गारहस्थ्य पञ्चमहायज्ञादि अकर्णनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां यातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाणसमस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परे कृत क्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषध विषचूर्णप्रयोगकृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रयनिवृत्त्यर्थं गृहे वसदां विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्र पौत्र धनधान्यतेजो लक्ष्म्यादि सकल संपत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे करिष्यमाण जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसादसिद्ध्यर्थम् आचार्यमुखेन अतिरुद्रमहायाग महाप्रायश्चित्त अंगशिवाराधनं कर्म करिष्ये। ओम
नमो हिरण्यबाहवे सेनान्दे दिशां च पतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जनाय त्वशीवते पृथीनां नमो नमो मृषाय विद्याधिनेन्नानां पतये नमो नमः हरिकेशाय विघ्ने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय नागक्षेत्नानां पतये नमो नमः सूताय हन्ताय पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो दृढेवाणिताय वृक्षाणां पतये नमो नमो भवन्तते पारिवस्कराजौषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजते पीडां पतये नमो नमः कृत्स्नवीताय धापते स्पनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः कुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिपते स्पनानां पतये नमो नमो पञ्चते परिपञ्चते स्ताजूनां पतये नमो नमो निचैरवे परिचनायान्यानां पतये नमो नमः सुधाभ्योऽध्यागं सुद्धोत्थां पतये नमो नमो सुमध्वो नक्तञ्जलद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषे कृतनायकुञ्जानां पतये नमो नमः इषुवद्भ्यो तन्नाभिभ्यश्च वो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विद्युद्भ्यश्च वो नमो नमो अस्यद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्चानेभ्यश्च वो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याघ्नेभ्यो विद्युन्देभ्यश्च वो नमो नमः गणाभ्यश्च ब्रह्मदेभ्यश्च वो नमो नमः गच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमो ऋषिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः संयुष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषवृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वनिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च उद्युक्तमेयाय नमः सहस्राक्षाय च शतसन्त्वने च नमो गिरिशाय च शितिविष्टाय च नमो वीधिस्तमाय च शवने च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीविषे च नमो वृद्धाय च संवर्धने च नमो गिरिजाय च प्रथमाय च नमः आशवेतादिनाय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रदाय च नमो प्रथमाय च प्रथमाय च नमो जघन्याय च बुद्ध्याय च नमः स्तोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च साम्याय च नमो ज्ञाय च सख्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वृन्धने च नमो वृद्धने च वरोधिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो विष्णवे च प्रवृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गणे च षुधिपते च नमस्ते कृष्णेश वेदायुधने च नमः स्वायुधाय च सुसन्धने च नमः श्रुत्याय च वत्थाय च नमः कात्याय च नेप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैकुण्ठाय च नमः कूप्याय च दास्याय च नमो निशाय च प्रत्याय च नमो मेघ्याय च विद्युत्याय च नमः एन्द्रियाय च रुप्याय च नमो वात्याय च रेष्मिनाय च नमो वास्तव्याय च नमः स्तुवाय च नमः स्तोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हृदये च हनीसे च नमो क्षेभ्यो हरिकेशेभ्यो नमः स्नानाय च नमः शम्भवे च जोगवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च पूर्ण्याय च नमः पार्याय च आर्याय च नमः प्रतरणाय गोत्रणाय च नमः आतार्याय च आद्याय च नमः शुक्लाय च महेयाय च नमः सिगत्याय च प्रवास्याय च नमः इरण्याय च प्रवथ्याय च नमः किंशलाय च क्षीणाय च नमः कवर्तने च वृष्टये च नमो गोष्ठ्याय च गृह्याय च वस्त्रप्याय च गेप्याय च स्वाख्याय च गक्वरेष्ठाय च नमो अहृदयाय च निवेष्ठ्याय च नमः पागं सव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय च दोर्त्याय च ओर्याय च सोम्याय च नमः पर्ण्याय च पर्णहत्याय च नमोपक्रमाणाय च विकृते च नमः आखिलते च प्रक्षिते च नमो क्षितिकेभ्यो जीवानामृतेभ्यो नमो क्षीणकेभ्यो नमो जन्मत्केभ्यो नमः आनिकेभ्यो नमः आमीकेभ्यः ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवत्पराचीनामुखाकृतिम् ॐ
भूः साम्प्रदाशिवरुद्रम् आवाह्यामि ॐ भुवः श्रीसाम्प्रदाशिवरुद्रम् आवाह्यामि ॐ सुवः श्रीसाम्प्रदाशिवरुद्रम् आवाह्यामि ॐ भूर्भुवस्वः श्रीसाम्प्रदाशिवरुद्रम् आवाह्यामि आवाहितसाम्प्रदाशिवरुद्राय नमः ध्यायामि ध्यानं समर्पयामि आवाह्यामि आसनं समर्पयामि पादारञ्जोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यवतोतशवे नमः नमस्ते अस्पृशन्वने बाहुभ्यां नमः यात एष शिवतमाशिवं भूवते धनुः शिवाचलभ्यायातवतजातोर्तुडया याते रुद्रशिवातोरसौदापापकाशिनी तजानस्तनुपाठन्दवजा गृहन्ताभिनाकृषैः यामिषं गृहन्तहस्तेरपरिषस्तवे शिवाङ्गिरित्रदां कुर्वाहिं से पुरुषं जगत् शिवे नवतथा स्वागिरीशाच्छावदांसि यथा नस्तरमविद्यकरचक्ष्मं सुमनासत् अध्यवोचदधिवक्ता प्रथमो नैव्यो विषक् अहेगश्च सर्वा अन्यं सर्वाश्च यातधान्यः असौ यस्ताम्रो अरुण उत बभ्रुसुमङ्गलः एतेवां रुद्राभिरो दिक्षुष्यिनाः सहस्रो वैशाखं हेड इवः असौ यो वसप्रतिनीलग्ने पौलोहितः उतैनं गोपादृशन्दर्शन्दहार्यः उतैनं विश्वाभूतानिषोडयातरः नमो अश्वनीलग्नेवायसा साक्षात् अथो जय सरस्वारोहन्तेभ्यो कर्णवः प्रमुञ्चन्द अस्मोभयोदात्योज्ञां याश्च देहस्तैरवप्राताभिगमोप अवतत्यथर्स्वं सहस्राक्षरशेषधे निशीर्यल्यानां मुखायोर्स्वनाभव विद्यन्धरस्कवर्गोपानवागुंसा अनेर्नस्येन आभूरस्य शङ्कते यातेः कर्मेणुष्टमास्ते भूरेणुः यास्मान् विष्णुतत्त्वलक्ष्मणापरिभुजा नमस्ते स्वायुधाजानात्माचित्रे उभाभ्याग्नेर्मोकाभ्यान्तरसङ्ग्रहे परिते तन्नोहे तस्मान् वृणाक्तो विश्वः अथो यैषुरित्तवारेऽस्मन्निदायितं शम्भवे नमः नमस्ते भगवन् विश्वेश्वराय नमः देवादित्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्रानिरकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय वर्तञ्जिताय श्रीमन्महादेवाय नमः नमो हरिण्यवाहवेदे नान्दे ईशान्तवृदेर्मोक्षेभ्यो हरिकेशेभ्यः प्रचोदामृतेर्मोर्वस्मिन्द्राय पृथीवदेवधीतामृतेर्मोर्मो मभ्रुषाय गान्धिरेन्द्रामृतेर्मोर्मो हरिकेशायोर्विजनवृष्टामृतेर्मोर्मो भवस्य क्षेत्रे जगतामृतेर्मोर्मो रुद्राजात्माविने क्षेत्राणामृतेर्मोर्मस्फूतायाहञ्चायवराणां पतजेतमोर्मो रोहिताजस्तवरजे वृक्षाणां मृतेर्मोर्मो दृढे पाणिराक्षाणां मृतेर्मोर्मो भवन्तजे भार्यवस्तिरायुषदेतामृतेर्मोर्म उच्चैर्घोषाया कृष्णमृतेर्मोर्वक्ष्णवीताजिधावते सत्त्वनां पतजे नमः नमः सहमानायव्याधने आमृतेर्मोर्वः कुभाय शङ्करे स्वेदानामृतेर्मोर्वो निषङ्गिण इषुधुमतेरस्कराणामृतेर्मोर्वो वञ्चते परिवञ्चते स्थायूनामृतेर्मोर्वो निचेर्वे परितरायान्यानामृतेर्मोर्वस्त्रिकादिभ्यो जिघागुंसुभ्यो भट्टरामृतेर्मोर्वो सुमभ्यो नक्तञ्जरद्भ्यो प्रगन्धानामृतेर्मोर्व उष्णीर्णे कृतनालुकुञ्जानामृतेर्मोर्व इषुमद्भ्यो तन्वादिभ्यस्तमोर्मोर्व आतन्वानेभ्यः प्रतिदधानेभ्यस्तमोर्मोर्व आदित्यद्भ्यो विद्युद्भ्यश्च ओर्मोर्वोऽस्यद्भ्यो विद्युद्भ्यस्तमोर्मोर्व आसीनेभ्यस्त्रानेभ्यस्तमोर्मोर्व सुबुद्भवजाग्रभ्यस्तमोर्मोर्वस्तिष्ठद्भ्यो धावद्भ्यश्च ओर्मोर्वस्सभाभ्यस्वाभ्यस्तमोर्मोर्व अश्वेभ्योऽष्टपदिभ्यस्तमोर्मः नम आव्याधनेभ्यो विन्देभ्यस्तमोर्मोर्वगुणाभ्यस्तमरेभ्यस्तमोर्मोर्व क्षेभ्यो गृत्थपदिभ्यस्तमोर्मोर्व प्रातेभ्यो प्रातपदिभ्यस्तमोर्मोर्व गणेभ्यो गणपतिभ्यस्तमोर्मोर्व रूपेभ्यो रूपेभ्यस्तमोर्मोर्व महद्भ्याक्षुलगेभ्यश्च ओर्मोर्वोर्थिभ्योऽर्थेभ्यस्तमोर्मोर्वोऽर्थेभ्यो रथपतिभ्यस्तमोर्मोर्वस्तेनाभ्यस्तेनादिभ्यस्तमोर्मोर्व क्षत्रभ्यस्तङ्ग्रहेतृभ्यस्तमोर्मोर्वस्तक्षभ्यो तथा कालेभ्यस्तमोर्मोर्वकुलालेभ्यः कर्माणेभ्यश्च ओर्मोर्वपुञ्जिष्टेभ्यो शालेभ्यस्तमोर्मोर्वैषुभ्यो धन्वकृद्भ्यस्तमोर्मोर्ववेदभ्यस्तनिभ्यश्च ओर्मोर्वश्वभ्यस्तवदिभ्यश्च ओ नमः नमो भवाय रुद्राय नमः सर्वाय नमः शुभदे नमो नीलग्रीवाय श्रीकण्ठाय नमः कवर्दिने अभ्युक्तकेयाय नमः सहस्राक्षाय शतधन्वने नमो गिरिशाय शिवपिष्टाय नमो मीनुत्तमाय नमो अक्षस्वाय वामनाय नमो हरेरवृषे नमो ऊर्ध्वाय संवर्धने नमो क्रियाय प्रथमाय नमः आशवेताय नमः शीघ्राय शीघ्राय नमः भव्याय वस्तुभ्याय नमः स्रोतस्याय दीप्याय नमो ज्येष्ठाय कृष्ठाय नमः पूर्वजाय नावरणाय नमो मध्वाय नावृद्धाय नमो रम्याय बुद्धिजाय नमः सोभ्याय प्रभयाय नमो जाम्याय क्षेम्याय नमः उरुपर्याय कल्याय नमः श्लोक्याय रामसान्याय भव्याय कक्ष्याय नमः श्रवाय
प्रतिश्रवाय नमः आशुरे नारदावतरथाय नमः शूराण्डावभिन्दते नमो ब्रह्मणे नमोरोधिने नमो बिल्मिने कवचने नमः श्रुताय तश्रुतसेनाय नमो नुभ्याय दाहनज्ञाय नमो विष्णवे प्रवेशाय नमो भूताय प्रहिताय नमो निगणे देवते चनमस्तीक्ष्णे वेदाग्ने नमः स्वायुधाय सुधन्वने नमः सुत्याय नमः कात्याय दीप्याय नमः सूत्याय सरस्याय नमो आद्याय वैधन्ताय नमः कूप्याय दावट्याय नमो वृषाय वृषाय नमो वेद्याय विद्युत्याय नमः एध्याय नमो वात्याय रेश्मिराय नमो वास्तव्याय वास्तुवाय नमः सोमाय रुद्राय नमः ताम्राय नमः शृंगाय पशुपतये नमः उग्राय भीमाय नमो प्रेरधाय नमो हंत्रे नमः नमो क्षेभ्यो ऋगेभ्यो नमः स्नाराय नमः शंभवे नमः शंकराय मयस्कराय नमः शिवाय शिवतराय नमः तीर्थ्याय पुण्याय नमः पार्याय आर्याय नमः प्रणाय पौत्रणाय नमः आधार्याय आद्याय नमः शस्याय नमः सिगत्याय प्रवाख्याय नमः हिरण्याय प्रवत्याय नमः किंजलाय दक्षिणाय नमः कवर्तने समस्तये नमो गोष्ठ्याय गृह्याय नमस्तत्याय गेह्याय नमः कात्याय तत्परेष्ठाय नमो अखविद्याय वेष्ठाय नमः पागुंद्याय तदस्याय नमः शुष्याय हरित्याय नमो लोप्याय दोप्याय ओप्याय नमः पुण्याय पर्णशद्याय नमो प्रमाणाय नाभिघ्नते च नमः आख्यते तप्रख्यते च नमो किरिकेभ्यो देवानागमसजेभ्यो नमो क्षीणकेभ्यो नमो किमुत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीयुत्केभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मारोहो येषां किञ्चनावत् यातेरुद्र शिवादरो शिवाश्वाहवेश्री शिवारुद्रस्य भेश्री तुजानोसे इमागं रुद्राय अक्षरवीराज प्रभरामहेमतिं यथा नष्टमसत्पदे तत्पदे विष्णुमुष्टङ्गनाभे अस्मिन्ननातुरं प्रणानोरुद्रौतरमस्कक्षेत्रीराजमसाविधेवते यच्छन्दयोष्टमुदनाय देविता तदस्यामतवर्तृप्रीतो मानो मानोपधेश्वरं मोदनाथं प्रजामान सर्वोत्तरवीरः मानस्तोकेन जयमान आजुषिमान रोषमानश्वेश्वरीरः वीरान् मानो प्रसादोधेरन्दोर्मसाधेवते आरात्ते गोघ्नवसपूर्विघ्ने क्षरद्वीराय सुन्दवस्मेधेस्तु रक्षा जानो अधिदेव प्रोक्ष्यथा दर्शनमच्छत्पुरः स्वहिष्ठुरङ्गर्तसञ्जीवानं मृगन्नाभीमुपहत्मुग्नं मृणादृत्रे दर्शमानो अन्यन्ते अस्मैवंसेनाः परिणोरुद्रस्य हेतुर्वणक्वरित्रेषस्वर्मदृषायोः अवस्थिराभद्रस्तनुष्टमेभ्यस्तोकायतनयामया नीरुष्टव शिवतव शिवोनुस्मराभव परमे वृक्षायुधं निधाय कृत्रिमदान आसर्विनाकं बिभ्रदागहि विकिरितविलोहि नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतुजोद्यवस्मन्योगन्दिताः सहस्राणि सहस्रधा लाखवोत्तम हेतुजः तासामीशानो भगवत्पराधीनामुखाकृति सहस्राणि सहस्रोणे रुद्रादिभूम्यां तेषाकं सहस्रजोदनेर्वन्वात्मसि नमोर्भ्येभ्यो देवति अस्मिन् मात्रिर्णवे अन्तरिक्षे भवाधि नीलग्रीवाशिकण्ठा सर्वाधाक्षमादराः ये नीलग्रीवाशिकण्ठादिकं रुद्रावशिताः ये वृक्षे नीलग्रीवाविलोषिताः ये भूता नामधिपरजो विशिखासक्कवर्धिनः ये अन्येषु विद्यन्ति पात्रे रुद्रोदनान् ये पथाम्बतिरक्ष इनपराजितः ये तीर्थानि पुनर्मृगान्तोरणिग्रहः एतां दत्तभोजागं दत्तदिशो रुद्रावस्त्रे तेषागं सहस्रजोदनेर्वन्वात्मसि नमो रुद्रेभ्यो जय विद्याञ्जे इन्दरक्षे जय विजयशां नम्बातो वृषभ्यस्तेभ्यो रजप्राजेभ्यशदक्षिणाशप्रेभ्योदेभ्योद्वास्तेभ्यो नमस्ते नमस्ते विष्णोस्त्रोद्वेष्णं ओजम्भेर्धामि हर नमः पार्वतीपतये हर हर महादेव ओम त्र्यम्बकं सुगन्धिं पुष्टिवर्धनं उर्वारुकमबन्धान् पुष्टोर्मुक्षीमावृतात् ये ते सहस्रमयं पादामृत्योवर्त्यानन्दवे तान् यज्ञस्वानिदासुर्वानवयामहे मृतवे स्वाहा मृतवे स्वाहा ओं नमो भगवते रुद्राय पाहि प्राणानां ग्रन्थिरसिर्तो मांशान्तकः तेनान्तेनाभ्याजस्व सदाशिवोम् महाभिषेक स्नानं समर्पयामि ओम इमं वस्त्राणि अवापिरतमदानिष्वाहारदेवत्रावणाकृते वस्त्रयज्ञं समर्पयामि ब्रह्मविष्णुमहेशेन ब्रह्मसूत्रकं यज्ञोपवीदानेन यदाङ्गबलावधिः यज्ञोपवीदार्थे पुष्पाक्षरां समर्पयामि श्रीखण्डं चन्द्रमदिव्यं गन्धाढ्यं सरोहरं विलेपनं सर्वश्रेष्ठाधार्याज्ञानमार्गः गन्धद्वारान्मुरादृशान्ति पुष्टाङ्गरीणीम् ईश्वरीकं सर्वभूतानां तामिहोपयेष्यं गन्धां धारयामि अर्चत प्रार्चत प्रियमेधागो अर्चता अर्चन्तपुत्रिका उदपुरन्नधृष्पर्चता अक्षतां समर्पयामि आजनेते प्रायोर्वारोहन्तु पुष्पणेः कृताश्च पुण्डरीकाण्यपुत्रस्य ग्रहा इमे पुष्पाणि समर्पयामि नवपूजां करिष्ये ओम वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः काली नमः कलविकलिनी नमः बलविकलिनी नमः बलप्रमथिनी नमः मनोन्मन्ये नमः
नवशक्तिपूजां समर्पयामि। ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने महास्वर्णपीठं समर्पयामि। स्वात्मनमस्तवनं शुद्धं तावद्यप्रमेश्वर अरण्यामि भव्याशं ऊर्जामावाहयाम्यहम्। ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहनपरिवार सर्वालङ्कारभूषितश्री साम्प्रदायरुद्रानं भूर्भुवस्वरों आवाहयामि। आवाहितोपवासमस्थापितोपवासन्निहितोपवासनिरुद्धोपव अवगुण्ठितोपव मृदीकणोपव व्याप्तोपव स्पन्दवृतोपव किमस्मादान्नित्यङ्गुरु। ॐ तत्पुरुषाय नमः देवादिभिः तन्नो प्रचोदयात्। वामदेवऋषिः पङ्क्तिश्चिन्नः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगवभजवरौ सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसनिरजो व्याघ्रधर्मात्तमासाः ध्येयो मुक्तापरागावृतर्सकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिनकोटिघटितनिरोच्चिष्कलोत्तुङ्गमौलिः। ॐ लं पृथिव्यात् प्रेम गन्धं प्यामि आकाशात् प्रेम पुष्पं प्रेमायुवात् प्रेम हातुं प्यामि भवनात् प्रेम निवेदं प्यामि समसोमात् प्रेम ताम्बूलं समर्प्यामि गन्धारिचोपचारितं पूज्य सकलाराधनैः स्वर्तमस्तु। प्रार्थना पूजां करिष्ये। महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, वृषभध्वजाय नमः, कृत्तिवासने नमः, कामाङ्कनाशनाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। द्वादशनामपूजां समर्पयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्महाग्नेश्वरीवानां धूपोऽयं प्रतिरक्षितां धूपमाघ्रापयामि। महागणाधीश्वराय नमः, अमृताय वक्त्राय नमः, धूपमाघ्रापयामि। दूरतिदूरदूर्पं बन्धो देवाराधे सत्निरवं भक्तमं विष्णुं देवभूतमोक्षतमसे आद्यन्द्रवत्तयोक्तमनिधाय वृतमया दीपं ग्रहाणदेवेश नैरोक्यविनाशः दीपं दर्शयामि। नैवेद्यार्थे विश्वाक्तर्षिः गायत्री श्रीनादेवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात्। ठम् अमृती भव। सत्यं तत्तेन परिषञ्चामि। इदं नालिकेरण्डं च कदलीफलं च लाजगुडं च महानैवेद्यं निवेदयामि। तत्सदमृतमस्तु। अमृतोपस्महे स्वाहा। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ ज्ञानाय स्वाहा, ॐ दानाय स्वाहा, ॐ प्रदानाय स्वाहा, ॐ ब्रह्मणे स्वाहा। अस्तुभ्यभ्यव्रतपाणिं समर्पयामि। समर्पित कदलीफलं च नालिकेरण्डं च लाजगुडं च महानैवेद्यं विसर्जयामि। तृप्तिरस्तु। अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजनविनियोगः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्त्वमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय महाकालीश्वरामः हेतोक्तकर्पूरमङ्गलनीराजदैवं दर्शयामि रक्षाद्धरजामि। ॐ ज्ञान्त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोदिवस्यैर्सादनं श्रीविघ्नेश्वराय नमः। सोमो वा एतस्य राज्यमादत्ते यो राजासन् राज्यो वासो मे नरते देवसुभामेतानि हवीगुंश भवन्ति एतावन्तो वै देवानागुं स्वाहा।
त एवास्मै सवान् वदच्छन्ति त एनं वनस्वन्ते राज्याय देवसूराजा भवति बहुग्वै बह्वश्वाजी बह्वजा विगाजी बहुव्रीहिजपाजी बहुमासुगाजी बहुहिरण्याजी बहुस्तिकाजी बहुदासपूरुषाजी रजपत्यै पुष्टिपत्यै बहुराजस्पोषाजी राजा अस्तु नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादो स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतलेखस्याय परस्य महेश्वरः तं सदाशिवरुद्रामहर्षिं महागणाधीश्वरः वेदोत्तरपुष्पाञ्जलिं समर्पयामि यानि कानि पापानि कृतानि निष्ठन्ति प्रदक्षिणपदैव पापोहं पापमात्मं पापात्मा भवं वः राहि मां कृपया देव शरणागतवत्सल प्रदक्षिणोस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजार्घ्यं समर्पयामि यस्य स्मृत्यादनामुक्त्या पूजादिक्रियादिषु नूनं सम्पूर्णतां यादिद्योवन्देतमच्युतम् अनेन इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्सु प्रणोत्यवस्थासु मनसा वाचा कर्मणा स्ताभ्यां विद्यावतरेण यत्कृतं यद्दत्तं यदोक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियेणाध्यात्मना वा हृदये स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रियताम् तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशप्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देवारोग्यं देहि मे परमेश्वर प्रसीद प्रसादां देहि ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था वदानिषगुं श्रीरद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिगुं श्रीर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या अम्मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोन्वदन्तु ॐ शान्तिः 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 हरिः ॐ